देवतानां वचः श्रुत्वा भगवान् वै पितामहः प्रत्युवाच सुसंत्रस्तान् कृतांतबलमोहितान् यस्येयं वसुधा कृत्स्ना वासुदेवस्य धीमतः कापिलं रूपमास्थाय धारयत्यनिशंधराम् तस्य कोपाग्निनादग्धा भविष्यन्ति नृपात्मजाः पृथिव्याश्चापि निर्भेदो दृष्टयेव सनातनः सगरस्य च पुत्राणां विनाशो दीर्घजीविनां पितामहवच श्रुत्वा त्रयस्त्रिंशदरिन्दमा देवाः परमसंहृष्टाः पुनर्जग्मुर्यथागतम् सगरस्य च पुत्राणां प्रादुरासीनात्मनां पृथिव्यां भिद्यमानायां निर्घातसमनिस्वनः तोभित्वा महीं सर्वे कृत्वा चाभिप्रदक्षिणम् सहिता सगरा सर्वे पितरं वाक्यमब्रुवन् परिक्रांता मही सर्वा सत्ववंतश्च सूदिताः देवदानवरक्षांसि पिशाचोरगकिन्नराः न च पश्यामहेष्वं तं अश्वहर्तारमेव च किं करिष्याम भद्रं ते बुद्धिरत्र विचार्यताम् तेषां तद्वचनं श्रुत्वा पुत्राणां राजसत्तमः
समन्युरब्रवीद्वाक्यम् सगरो रघुनंदन। भूयः खनत भद्रं वो निर्भिद्य वसुधातलम् अश्वहर्तारमासाद्य कृतार्थाश्च निवर्तथा। पितुर्वचनमासाद्य सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि रसातलमभिद्रवन् खन्यमाने ततस्तस्मिन् ददृशुः पर्वतोपमम् दिशागजं विरूपाक्षं धारयन्तं महीतलम्। पर्वतवनां कृत्स्नां पृथिवीं रघुनन्दन शिरसा धारयामास विरूपाक्षो महागजः। यदा पर्वणि काकुत्स्था विश्रमार्थं महागजः खेदाच्चालयते शीर्षं भूमिकम्पस्तदा भवेत्। ते प्रदक्षिणं कृत्वा दिशापालं महागजं मानयं तो हि ते रामा जग्मुर्भित्वा रसातलम्। ततः पूर्वां दिशं भित्वा दक्षिणां बिभिदुः पुनः दक्षिणस्यामपि दिशि ददृशुस्ते महागजम्। महापद्मं महात्मानं सुमहत् पर्वतोपमं शिरसा धारयन्तं ते विस्मयं जग्मुरुत्तमम्। ततः प्रदक्षिणं कृत्वा स
सगरस्य महात्मनः षष्टिः पुत्रसहस्राणि पश्चिमां बिभिदुर्दिशम् पश्चिमायामपि दिशि महान्तमचलोपमम् दिशागजं सौमनसं ददृशुस्ते महाबलाः तं ते प्रदक्षिणं कृत्वा पृष्ट्वा चापि निरामयम् खनन्तः समुपक्रान्ताः दिशं हैमवतीं ततः उत्तरस्यां रघुश्रेष्ठ ददृशुर्हेम पाण्डुरम् भद्रं भद्रेण वपुषा धारयन्तं महीमिमाम् समालभ्य ततः सर्वे कृत्वा चैनं प्रदक्षिणम् षष्टिः पुत्रसहस्राणि बिभिदुर्वसुधातलम् ततः प्रागुत्तरां गत्वा सागराः प्रथितां दिशम् रोषादभ्यखनन् सर्वे पृथिवीं सगरात्मजाः तु सर्वे महात्मानो भीमवेगा महाबलाः ददृशुः कपिलं तत्र वासुदेवं सनातनम् यं च तस्य देवस्य चरन्तमविदूरतः प्रहर्षमतुलं प्राप्ताः सर्वे ते रघुनन्दना हयहरं ज्ञात्वा क्रोधपर्याकुलेक्षणाः नित्रलाङ्गलधराः नानावृक्षशिलाधराः अभ्यधावन्त संक्रुद्धाः
तिष्ठ तिष्ठेति चाब्रुवन्। अस्माकं त्वं हितुरगम् यज्ञेयं हृतमानसि दुर्मेधस्त्वं हि संप्राप्तान् विद्धिनः सगरात्मजान्। श्रुत्वा तु वचनं तेषां कपिलो रघुनन्दना रोषेण महता विष्टो हुंकारमकरोत्तदा। ततस्तेना प्रमेयेना कपिलेन महात्मना भस्मराशि कृता सर्वे काकुत्स्थ सगरात्मजाः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीय आदिकाव्ये बालकाण्डे चत्वारिंशत् सर्गः।